ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप छन्दः चामुंडा देवता अंगन्यासोक्तमातरो बीजं दिग्बंध देवतास्तत्वं श्री जगदंबा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोगः ओम नमश्चंडिकायै मार्कंडेय उवाच ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघंटेति कूष्मांडेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नव दुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसंकटे नापदं तस्य पश्यामि शोक दुःख भयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तन्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोग समन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां अभयाय च धारयन्त्यायुधानीतं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना
जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्डा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चुबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशेदनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नलकूबरी स्कन्दयो खड्गिनी रक्षेत् बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखांशूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं बुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्दंष्ट्राकराली च केशाञ्चैर्वोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसानि अस्ति मेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्षतु चण्डिके पन्थानं सुपथा रक्षेत् मार्गं क्षेमथा राजद्वारे महालक्ष्मी विजया सर्वतस्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदि चेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं
प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेष्व पराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्व पराजितः जीवेत् वर्षशतम् साग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डागिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेत्राज्ञः तेजो वृद्धिकरम् परम् यशसा वर्धते सोऽपि कीर्तिमण्डित भूतले जपे सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा यावद्भूमण्डलम् धत्ते सशैलवनकाननम् तावत् तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः लभते परमम् रूपम् शिवेन सह मोदते। ॐ ॐ अस्य श्री अर्गला स्तोत्र महामन्त्रस्य विष्णुर्ऋषिः अनुष्ठुप् छन्दः श्रीमहालक्ष्मी देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच। ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वं देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते। मधुकैढव विद्रा विविधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुर निर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्ड विनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि।
चण्डिके सततम् ये त्वाम् अर्चयन्तीह भक्तितः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यम् देहि मे परमम् सुखम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि द्विषताम् नाशम् विधेहि बलमुच्चकैः रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणम् विधेहि परमम् श्रियम् रूपम् देहि जयम् देहि यशो देहि द्विषो जहि सुरासुरशिरो रत्न निघृष्ट चरणेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु रूपम् देहि जयम् देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपम् देहि जयम् देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देवि प्रचण्ड दोर्दण्ड दैत्यदर्प विनाशिनि रूपम् देहि जयम् देहि यशो देहि द्विषो जहि देवि भक्तजनोद्धाम दत्तानन्दोदयेऽम्बिके रूपम् देहि जयम् देहि यशो देहि द्विषो जहि पत्नीम् मनोरमाम् देहि मनोवृत्तानुसारिणीम् तारिणीम् दुर्गसंसार सागरस्य कुलोद्भवाम् इदम् स्तोत्रम् पठित्वा तु महास्तोत्रम् पठेन्नरः स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्ठुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सौमार्धधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामभिकीलकम् सोऽपि क्षेमम् अवाप्नोति सततम् जाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवताम् देवि स्तोत्रमात्रेण सिध्यति। न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिध्येत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिध्यन्ति लोकशङ्कामिमाम् हरः कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम्। स्तोत्रम् वै चण्डिकायास्तु तच्च गुप्तम् चकारसः समाप्तिर्न च पुण्यस्य ताम् यथावन्नियन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेवम् न संशयः कृष्णायाम् वा चतुर्दश्याम् अष्टम्याम् वा समाहितः ददाति प्रतिगृह्णाति
नान्यथैषा प्रसिद्ध्यति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलाम् विधायैनाम् नित्यम् जपति संस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यडतस्तस्य भयम् क्वापीह जायते नापमृत्युवशम् याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुण्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदम् प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यम् यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किम् जनैः ॐ खड्गम् चक्रगदेषु चापपरिघान् शूलम् भुशुण्डीम् शिरः शङ्खम् सन्दधतीम् करैस्त्रिनयनाम् सर्वाङ्गभूषावृता याम् हन्तुम् मधुकैडभौ जलजभूस्तुष्टावसुप्ते हरौ नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकथ्यतेष्टमः निशामय तदुत्पत्तिम् विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्रानि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनम् वनम् स तत्राश्रममद्राक्षीर्द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्तौ कञ्चित्सकालम् च
मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे। सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हितत् मद्वृत्यैस्तैरसद्वृत्तैः धर्मतः पाल्यतेन वा न जाने स प्रधानो मे शूरहस्ति सदा मदः। मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः। अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितः स्वादिदुःखेन क्षयं कोशो गमिष्यति। एतच्छान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः। स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्म्य वचस्तस्य भूपतेः प्रणयोदितम्। प्रत्युवाच सतं वैश्यः प्रश्रया वदतो नृपम्। वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम्। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणाम् कुशला कुशलात्मिका। प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतम्। कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरता मनः। यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते। करोमि किं यन्न मनस्तेषु
अप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायम् यथार्हम् तेन संविदम्। उपविष्टौ कथा काश्चित् चक्रतुम् वैश्यपार्थिवौ राजोवाच भगवंस्त्वामहम् प्रष्टुमिच्छाम्येकम् वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय तताम् विना मम त्वम् गदराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यदाज्ञस्य किमेतन्मुनिसत्तम अयम् च निकृतः पुत्रैः दारैर्भृत्यैस्तथोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेव तथाहम् च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवम् पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यम् किं तु तेन हि केवलम्। यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम्। मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुषव्याघ्र साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगते तच्चराचरम्। सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेः हेतुभूता सनातनी स
संसार बंध हेतुश्चे सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतु विच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिः तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिः बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुः जगत्ये कार्णवीकृते आस्थीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् तुष्टावयोगनिद्राम् ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयाम् विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम् निद्राम् भगवतीम् विष्णोः अतुलाम् तेजसप्रभुः। ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वम् देव जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वम् च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिः मोहरात्रिश्च दारुणा त्वम् श्रीस्त्वमीश्वरी त्वम् ह्रीस्त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिः त्वम् शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा
शङ्खिनी चापिनी बाण भुशुण्डी परिघायुध सौम्या सौम्यतराशेष सौम्येऽर्धस्तु अतिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाकिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पादाद्धियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतु महेश्वरः विष्णुः शरीरग्रहण महमीशानयेव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्तं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिका बाहु हृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उक्तस्थौ च जगन्नाथः तथा भुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सददृशे च तौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावक्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येण वरेणात्र एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गदितो भगवान् कमले क्षणः आवाम् जहिनयत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते महालक्ष्मी ध्यानम् ॐ अक्षस्रक् परशुङ्गदेषु कुलिशम् पद्मम् धनुकुण्डिकाम् दण्डम् शक्तिमसिम् च चर्म जलजम् घण्टाम् सुराभाजनम् शूलम् पाशसुदर्शने च ददतीम् हस्तैः प्रबालप्रभाम् सेवे सौरिभमर्दिनीमिह महालक्ष्मीम् सरोजस्थिताम्
ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्णमब्दशतम् पुरा महिषे सुराणामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गदास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशा कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनाम् यमस्य वरुणस्य च अन्येषाम् चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वत् कथितम् सर्वममरारिविचेष्टितम् शरणम् वप्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थम् निशम्य देवानाम् वचांसि मधुसूदनः चकारकोपम् शम्भुश्च भृकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहत्तेजस्तच्चैक्यम् समगच्छत् अतीव तेजसः कूटम् ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलम् तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तम् तदभून्नारी व्याप्तलोकत्रयम् त्विषा यदभूच्छाम्भवम् तेजस्तेजा जायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मम् मध्यम् चैन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनाम् च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूता प्राजापत्येन तेजसा नयनत्रितयम् जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावलिनस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिवा ततः समस्तदेवानाम् तेजो राशिसमुद्भवाम् ताम् विलोक्य मुदम् प्रापुरमरा महिषार्दिताः शूलम् शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रम् च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः शङ्खम् च वरुणः शक्तिम् ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापम् बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो गण्डामैरावताद्गजात् कालदण्डाद्यमो दण्डम् पाशम् चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालाम् ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मीन्दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुम् चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दंशनम् अमलान पङ्कजाम् मालाम् शिरस्युरसि चापराम् अददज्ज्वलधिस्तस्यै पङ्कजम् चातिशोभनम् हिमवान् वाहनम् सिंहम् रत्नानि विविधानि च ददावशून्यम् सुरया पानपात्रम् दनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै दत्तेय पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा
सम्मानितानादोच्चैर्साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितम् नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुस्सकला लोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यम् अमरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्तु रुदायुधाः आकिमेतदिति क्रोधाराभाष्य महिषासुरः अभ्यधावत तम् शब्दमशेषैरसुरैर्वृतः स ददर्श ततो देवीम् व्याप्तलोकत्रयाम् त्विषा पादाक्रान्त्या नत भुवम् किरीटोल्लिखिताम्बराम् क्षोभिताशेषपातालाम् धनुर्जा निःस्वनेन ताम् दिशो भुजसहस्रेण समन्दाद्व्याप्य संस्थिताम् ततः प्रववृते युद्धम् तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानाम् च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानाम् शतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः मृतो रथानाम् कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानाम् च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्ति केचित् पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणा शतसहस्रशः युयुधुस्थे परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणा शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपादैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशंहताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरोघेण कृता केचिद्रणाजिरे शल्यानुकारिण प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्चिन्नाच्छिन्न ग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्न जङ्घास्त्वपरे पेतुरुर्व्याम् महासुराः एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृताः
छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीत परमायुधाः न मृदुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्न शिरस खड्ग शक्तिरिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र विसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तदाम्बिका निन्येक्षयम् यथा वह्निस्तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन् दूतकेसरः शरीरेभ्यो मरारीणाम् असूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुषुर्देवा पुष्पवृष्टिमुचो दिवी